महादेव्ये नमः सौन्दर्यलहरि तवाधारे मूले सहसमययालास्य परया नवात्मानम् मन्ये नवरसमहाताण्डवनडम् उभाभ्याम् एताभ्याम् उदयविधिम् उद्दिश्य दयया सनाथाभ्याम् जज्ञे जनगजननी मज्जगदिदम् गदेर्माणि कृत्वम् गगनमणिभिः सान्द्रखडिदम् किरीडम् ते हैमम् हिमगिरिसुते कीर्तयदियग सः नीडे यच्छायाचुरणशबलम् चन्द्रशकलम् धनुः शौनासीरम् किमिति न निबध्नादिधिषणा धुनोदुध्वान्दम् नः तुलिदलिदेन्दी वरवनम् खनस्निग्धस्लश्नम् तव शिवे यदीयम् सौरभ्यम् सहजम् उपलब्धुम् सुमनसः वसन्द्यस्मिन्मन्ये वलमथनवाडीविडपिनाम् तनोदुक्षेमम्नः तव वदन सौन्दर्यलकरी परीवाकस्रोतः सरणिरिव सीमन्दसरणिः वहन्दी सिन्धूरम् प्रबलकबरी कबरीभारतिमिरद्विषा वृन्दैः बन्दिकृतमिव नवीनार्क नवीनार्ककिरणं अराळैः स्वाभाव्यात् अलिकळपसश्रीभिः अलकैः परीदम् ते वक्त्रम् परिहसदि पङ्गेरुहरुचिम् दरस्मेरे यस्मिन् ದಶನ ರುಚಿ ಕಿಂಚಲ್ ಕರುಚಿರೇ ಸುಗಂಧೌ ಮಾದ್ಯಂದಿ ಸ್ಮರದಹನ ಚಕ್ಷು ಮಧುಲಿಹ ಲಲಾಡಂ ಲಾವಣ್ಯದ್ಯುದಿ ವಿಮಲಂ ಆಭಾದಿ ತವ ಯದ ದ್ವಿತೀಯ ಖಡಿದಂ ಚಂದ್ರಶಕಲಂ ವಿಪರ್ಯಾಸನ್ಯಾಸಾತ್ उभयमभिसम्भूय जमिधः सुधाले पस्यूदिः परिणमदिराकाहिमकरः भ्रुवो भुग्ने किञ्चिद् भुवनभयभङ्गम् व्यसनिनि द्वितीये नेत्राभ्याम् मधुकररुजिभ्याम् हृदगुणम् खनुर्मन्ये सव्येतरकरगृहीतम् यदि पतेः प्रकोष्ठे मुष्टौ ज स्थगयति निगूढान्तरम् उमे सूदे सव्यम् तव नयनम् अर्कात्मकतया क्रिया माम् वामम् ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलिदहे माम्बुजरुजिः समाधत्ते सन्ध्याम् दिवसनिशयोः अन्तरचरीम् विशालाकल्याणि स्फुटरुजिः अयोध्याकुवलयैः कृपाधाराधारा किमपि मधुरा आभोगवधिका अवन्दी दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवम् तत्तन्नामव्यवहरणयोग्या विजयदे कवीनाम् सन्दर्भस्तपगमकरन्धैकरसिकम् कडाचव्याच्चेव भ्रमरकलभौ कर्णयुगलम् अमुञ्जन्तौ दृष्ट्वा तव नवरसास्वादतरलौ स्वादतरलौ असूयाः संसर्गात् अलिगनयनम् किञ्चिदरुणम् शिवे श्रृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गाया गिरिशचरिदेवि स्मयभदी हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखीषु स्मेरा ते मयि जननि दृष्टिः सकरुणा गदे कर्णाभ्यर्नम् गरुदैव पष्माणि दधति पुराभेत्तुः चित्तप्रमरदसविद्रावणबले इमे नेत्रे गोत्राधरपदि कुलोत्तम् सकलिके तवा कर्णाकृष्ट स्मरशरविलासम् कलयदः विभक्तत्रैवर्ण्यम् व्यधिकरिदलीलाञ्जनतया पिभादित्वम् नेत्र हृदयमिदम् ईशानदयिदे पुनः स्रष्टुम् देवान् द्रुहिणकरिरुद्रानुपरदान् रजः सत्त्वम् बिभ्रत्तम इति गुणानाम् त्रयमिव पवित्रीकर्तुम् नः हृदये दयामित्रैर्नेत्रैः अरुणधवळ श्यामरुचिभिः नदकशोणो गङ्गा तपनतनयेदि ध्रुवममुम् त्रयाणाम् तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयम् यादि जगदि तवात्येपुः सन्दः करणिधरराजन्यतनये त्वदुन्मेषा जादम् जगदिदमशेषम् प्रलयतः परित्रादुम् शङ्गे परिहृदनिमेषास्तव दृशः नमः